तिरंगा आगछ पुत्र ओम पताका तलवार सर्वम भाला फरसा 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 नांचाको नांचाको चाकू डंबल ये ब्रह्मचार्य न धनुर्विद्या प्रतिशत सर्वा व्यवस्था विघ्नेश आसनम ये कुर्वन्ति तस्मात् पूर्वं सर्वं कार्पेट नीत्वा तत्र प्रसारयिष्यति चत्वारि दत्तवान् आसं तस्मिन् दिने ते अन्नत्रय कुत्र अस्ति तत्र किमर्थं दत्तं न ज्ञात्वा तद् याचित्वा आनय सज्जा तलवार कुत्र अस्ति आने एषा किं करिष्यति द्वौ तु नास्ति कः तत्र प्रदर्शनार्थम् अस्ति गदा आनन्तो ओम झण्डा तु न धृतवान् एष स लघु धृत्वा आगमिष्यति पुनः सर्वत्र एकैक तिरङ्गा एवं तु किन्तु तिरङ्गा निजे न भविष्यति ସେଟା ଯେଇ ସାର୍ ପହଞ୍ଚିଯ ମୁଁ ଫୋନ୍ କଲ Thank you.
Thank you.